व्याख्या मुद्रां करसरसिजे पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इतिहामुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः। एतस्य संस्कृत शौर्यम् इतिहामुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः यथा जानन्ति साम्प्रतं महाभाष्यस्य तृतीयाध्यायस्य तृतीयपादस्य द्वितीयाह्निकस्य तत्र विचारः चलति। अद्य पूर्वं भविष्यति मर्यादावचने वरस्मिन् इति सूत्रविषये विचारः भवति। पूर्वं पश्यामः वयं काशिकाग्रन्थं। काशिकाग्रन्थे तावत् विचारः भवति यत् नाद्यतनवद् इति यत् सूत्रं वर्तते, सम्पूर्णं सूत्रमस्ति नाद्यतनवत् क्रियाप्रबन्धसामीप्योः। अत्र नाद्यतनवत् इति अंशः अत्र अनुवर्तते। तेन अक्रिया प्रबंध समीप्यार्थस्थं च वचनम्। यतोहि तत्र भविष्यति नारायण तत्र नाद्यतनवत् क्रिया प्रबंध सामीप्ययोः इति यत् सूत्रं वर्तते, तत् सूत्रं क्रिया प्रबंध सामीप्ययोः अर्थयोः भूतान्यद्यतने भविष्यद्यतने च यत् लङ् लुटौ विहितौ भवतः तयोः अयं प्रतिषेधं विदधाति। अर्थात् अनद्यतनवत् प्रत्यय विधिर् न भवति क्रिया प्रबन्धे सामीप्ये च गम्यमाने इति एतत् सूत्रस्य अर्थः पूर्वं कृतः आसीत्। भविष्यति गम्य मर्यादावचने वस्मिन् इति यत् सूत्रं वर्तते, तत्सूत्रम् अक्रिया प्रबंध सामीप्यर्थस्थं च एतद् वचनं वर्तते। यत्र क्रिया प्रबंध सामीप्ययोः अर्थस्य स्थितिर्नास्ति तद्विषये एतत् सूत्रं प्रवर्तते। तेन भविष्यति काले मर्यादावचने सति अवरस्मिन् प्रविभागे अन्यद्यतनवत् विधिर्न भवति। यो अयम् अध्वा गन्तव्यः आपाटलिपुत्रात् तस्य यद अवरम कौशाम्ब्याः तत्र द्विरोदनं भोक्ष्यामहे। अत्र एवं एतस्य उदाहरणं वर्तते। यथा उक्तम् अत्र भविष्यति काले मर्यादावचने, भविष्यति काले भी भवतु मर्यादावचने, मर्यादा नाम तत्र मर्यादा इति शब्दः अत्र अवधिविशेषस्य वाचकः भवति। यत् मर्यादा विधि इति द्वौ भेदौ भवतः अवधेः। तत्र अवधिवाचकः यः शब्दः वर्तते तस्य मर्यादा इत्यर्थकः स्यात्। यथा आपटिलपुत्रत्वात्, अत्र मर्यादा तेन विना मर्यादा तत्सहितः विविधि। पुत्रात् इत्यस्य अर्थः भवति पाटलिपुत्रात् प्राक्, अव्यवहित प्राक्। तो यः अयम् अध्वा गन्तव्यः पाटलिपुत्रात् तस्य यद् अवरं कौशाम्ब्यः मार्गः तस्य द्विरोदनं भोक्ष्यामहे। तत्र भविष्यत्कालः वर्तते। आपटिपुत्रात् इत्यत्र मर्यादावचनम् अपि गम्यमानं वर्तते। तस्य अवरस्मिन् भवति अत्र कौशाम्ब्याः तस्मिन् मार्गे। अतः अत्र अनद्यतनवत् प्रत्यय विधिर्न भवति, अनद्यतनवत् न भवति, अद्यतनवत् भवति इत्यर्थः। एवं तस्य तात्पर्यं वर्तते द्विरोदनं भोक्ष्यामहे।
तत्र सक्तून् पास्यामः। अत्रापि तथैव वर्तते। अतएव यत्र अत्र अनद्यतन इत्यस्य स्थितिर्नास्ति, अद्यतन विषये एव तस्य स्थितिः वर्तते इत्यर्थः। भविष्यति इति किम्? यतो यत्र भविष्यति इत्यर्थः अत्र दत्तो वर्तते, तस्य किं तात्पर्यं? यो अयमध्वा गतः अपाटलिपुत्रात् तस्य यदवरं कौशम्यः तत्र युक्ता अध्येमहि। अत्र किमस्ति? अत्र भूतकालः गम्यमानः वर्तते, तस्मात् धेतोः अत्र न भवति। एवं तत्र द्विरोदनम् अभुञ्ज्महि, तत्र सक्तोन् पिबामः। अभुञ्ज्महि इत्यत्रापि भूतकालः, सक्तोन् अपिबाम इत्यत्रापि भूतकालः। अतः भूतकालस्य सत्त्वात् चेत् अत्र भविष्यति शब्दः न स्यात्। अत्रापि तत्कार्यं भवितुमर्हेत् इति कृत्वा तत्कार्यं न भवेत्। एतदर्थम् अत्र भविष्यति इति कथनम् अत्र चरितार्थं भवति। मर्यादावचने इति किम्? अर्थात् मर्यादावाचकः शब्दः अत्र प्रयुक्तः भवेत् इति कथनस्य कः आशयः? तो यो मध्वा निरधिकः गन्तव्यः तस्य यदवरं कौशाम्यः तत्र द्विरोदनं भोक्तास्महि। अत्र निरवधिकः इति अत्र उक्तं वर्तते। योऽयम् अध्वा निरवधिकः गन्तव्यः, तत्र अवधिर्न भवेत्। एवं रीत्या एकस्मिन्नेव दिने तस्य मार्गस्य तत्र सम्यक्तया प्रापणं न भवितुमर्हति इति कृत्वा अत्र भविष्यत् अनद्यतन भविष्यत् कालः गम्यमानः वर्तते इति कृत्वा अत्र लुट्लकारस्य प्रयोगः भवति। यो मध्वा निरवधिकः गन्तव्यः तस्य यदवरं कौशवः तत्र दूरं भोक्तास्महि इति भवति। अत्र एवं सक्तून् पातास्मः इति भवति। कौशम्यास्तत्र द्विरोदनं भोक्तास्महे तत्र सक्तून् पातास्मः एवं रूपेण प्रयोगः भवति। न क्षम्यतां, यदवरं कौशम्यः तद्विरोदनं भोक्तास्महे तत् सक्तून् पात इति प्रयोगः। अवरस्मिन् इति प्रयोगस्य विषये अपरस्मिन् इत्यस्य किमर्थम् अत्र तत्र प्रयोगः वर्तते? अवरस्मिन् इति भवतु, मर्यादावचने भवतु। अवरस्मिन् इत्युक्ते यो मध्वा गन्तव्यः अटलपुत्रात् तस्य यत् परं कौशम्यः तत्र द्विरोदनं भोक्ष्यामः। अत्र पर तत्र अवर इति विवक्षितः नास्ति, अपितु पर इति विवक्षितः वर्तते। अतः अत्र न भवति। तो भोक्तास्मः अतएव अत्र अनद्यतनवत् कार्यं न भवति, अद्यतनवत् कार्यं भवति इत्यर्थः। ये सूत्रे देशं कृता मर्यादा उत्तरोत्तर कालकृता। तो यह देशकृता मर्यादा वर्तते, उत्तरोत्तर कालकृता मर्यादा वर्तते। तत्र च विशेषं पक्ष्यति। तत्र विशेषं किमस्ति इति अग्रे तत्र एतस्य विषये चिन्तनं भवति। एवं तत्र काशिका ग्रन्थे सूत्रमिदं व्याख्यातम्। पश्यामस्तावत् वयं भाष्ये कीदृशः विचारः। भाष्ये तावत् भविष्यति मर्यादा वचने वरस्मिन् नीति अक्रिया प्रबन्धार्थम्। यदा काशिकाकारः एतस्य विषये उक्तवान् तथैव वार्तिककारः अपि वदति यदि भविष्यति मर्यादा वचने भविष्यति मर्यादा वचने वचन भविष्यति मर्यादा वचने वरस्मिन् इति यत् सूत्रं कार्यं करोति तत् अक्रिया प्रबन्धार्थं वर्तते। क्रिया प्रबन्ध विषये एतस्य प्रवृत्तिर्न भवति। तत्र यतोहि तत्र पूर्वसूत्रेणैव प्रवृत्तिर्जायते। अतः पूर्वसूत्रात् भिन्नार्थे अर्थात् अक्रिया प्रबन्धार्थे अयम् आरम्भः वर्तते। अत्र कैयटः प्रतिपादयति केवलम् अक्रिया प्रबन्धार्थं नास्ति, अक्रिया प्रबन्धार्थः एव अयम् आरम्भः नास्ति, अपितु असामीप्यार्थश्चापि वर्तते। एतच्च उपलक्षणं तेन असमीप्यार्थं चेति द्रष्टव्यं वचन सामर्थ्यात् न क्रिया प्रबन्ध सामीप्ययोरिति निवृत्तम्। अर्थात् नाद्यतनवत्
अत्र यत् सूत्रं वर्तते नाद्यतन क्रियाप्रबन्ध सामीप्ययोः, अत्र नाद्यतनवत् इत्येव अनुवर्तते, क्रियाप्रबन्ध सामीप्ययोः इत्यंशस्य अनुवृत्तिः एतत् सूत्रेण भवति, तद्भिन्नार्थे एतत् सूत्रस्य प्रवृत्तिः जायते इत्यादि। क्रियाप्रबन्धार्थम् इति चेत् वचनानर्थक्यम्, पूर्वं तत्र क्षम्यताम् एकं वाक्यं वर्तते भाष्यकारीयं, किमुच्यते अक्रियाप्रबन्धार्थे, न पुनः क्रियाप्रबन्धार्थोऽपि स्यात्। अत्र किमुच्यते क्रियाप्रबन्ध अक्रियाप्रबन्धार्थः इति आरम्भः वर्तते इति भवान् वक्ति। अत्र एवं वक्तव्यं भवेत् यत् क्रियाप्रबन्धार्थोऽपि स्यात् इति वक्तुं शक्नुयात्। उच्यते क्रियाप्रबन्धार्थमिति चेत् वचनानर्थक्यम्, क्रियाप्रबन्धार्थम् इति एतत् सूत्रं स्यात् तर्हि एतस्य वचनस्य अनर्थक्यं भवति। क्रियाप्रबन्धार्थम् इति चेत् वचनम् अनर्थकं भवति। सिद्धं क्रियाप्रबन्धे पूर्वेणैव अर्थात् पूर्वसूत्रेणैव क्रियाप्रबन्धविषये तत्कार्यं पूर्वमेव कृतं वर्तते पूर्वसूत्रेण, पुनः एतत्सूत्रेण तदेव कार्यं कथं विहितं स्यात्। अतः एतत्सूत्रं व्यर्थं स्यात्। एतदर्थम् अत्र अक्रियाप्रबन्धार्थम् इदं सूत्रं वर्तते इति ज्ञातव्यं भवति। अग्रे तत्र भाष्यकारः पुनः प्रयोजनं कथयति, इदं तर्हि प्रयोजनम् अनहोरात्राणाम् इति वक्ष्यामि, इह च मा भूत् योऽयं 30 रात्र आगामि तस्य यः अवरः 15 रात्र इति। अर्थात अहोरात्र विषये तस्य सूत्रस्य प्रवृत्तिर्न भवति इति तत्र प्रयोजनं ज्ञास्यामः। यथा प्रयोगः वर्तते, इह मा भूत् योऽयं 30 रात्र आगामि, तो योऽयं 30 रात्रः आगामि तस्य यः अवरः 15 रात्रः, एवं रूपेण अत्र प्रयोगाय तथा करणीयम्। एतस्मिन् विषये अत्र वार्तिककारः कथयति, अहोरात्र प्रतिषेधार्थम् इति चेत् न अनिष्टत्वात्। अहोरात्र प्रतिषेधार्थम् इति भवान् चेत् कथयति तन्न समीचीनम्। अनहोरात्राणाम् इत्यस्य कथने उचितं नास्ति। अहोरात्र प्रतिषेधार्थम् इति चेत् न अनिष्टत्वात्, अहोरात्र प्रतिषेधार्थम् इति चेत् तन्न करणीयं। किं कारणम्? अनिष्टत्वात्। अत्रापि नाद्यतनवत् इत्येव इष्यते इति। एवं रूपेण, यतोहि अत्र अनहोरात्राणि काल विभागे अनहोरात्राणि इति सूत्रम् अग्रे वर्तते, तो एवं तस्मिन् विषये अत्र उच्यते। भाष्यकारः पुनः तत्र अन्यत् प्रयोजनं कथयति, इदं तर्हि प्रयोजनं भविष्यति इति वक्ष्यामि, भविष्यति इति वक्ष्यामि। इह मा भूतो मध्वागत आपटिपुत्रात् तस्यदरं साकेतात्। अत्र न भवेत् इति कृत्वा अत्र भविष्यति इति कथयिष्यामः। अग्रे तत्र उच्यते न अनिष्टत्वात्, अर्थात् तत्करणीयं न भवितुम् अर्हति अनिष्टत्वात्। अत्रापि नाद्यतनवत् इत्येव इष्यते, अद्यतनवत् विषये नेष्यति इत्यर्थः। अग्रे तत्र भाष्यकारः कथयति, इदं तर्हि प्रयोजनं मर्यादा वचन इति वक्ष्यामि, मर्यादा वचने भवति। इह मा भूत् यो मध्वा अपरिमाणः गन्तव्यः तस्यदरं साकेतात्। अत्र न भवेत् इत्यर्थः। यतोहि अत्र मर्यादा वाचकः कश्चन शब्दः प्रयुक्तः नास्ति। अतः अत्र मर्यादा वचने एव स्यात्। एतस्मिन् विषये भाष्यकारः प्रतिपादयति, इदं तर्हि प्रयोजनम् अवरस्मिन् इति वक्ष्यामि। अत्र अवरस्मिन् इति कथयामः। इह मा भूत् यो मध्वा पाटलिपुत्रात् गन्तव्यः तस्यदरं साकेतात् इति न भवेत्, अत्र न भवेत्। एतदर्थम् अत्र उच्यते। नानिष्टत्वात्, यतो यत्र अनिष्टं न भवति। अत्रापि नाद्यतनव इत्येव इष्यते।
अर्थात एतत् यत् कथनं वर्तते तदपि न अनिष्टत्वात् तादृशः प्रयोगः न भवति अनिष्टत्वात् अत्रापि अनद्यतनवत् इत्येव इष्यते। तस्मात् सुष्ठु उच्यते भविष्यति मर्यादा वचनेवरस्मिन् इति अक्रिया प्रबन्धार्थम इति यत् पूर्वं भाष्यकारस्य प्रतिपादनं वर्तते तस्यैव समर्थनम् अनेन वाक्येन तस्मात् सुष्ठु उच्यते भविष्यति मर्यादा वचने अवरस्मिन् इति अक्रिया प्रबन्धार्थम क्रिया प्रबन्धार्थम चेत् वचनानर्थक्यम् इति यत् प्रतिपादनं तदेव तर्कसंगतम् एतत् सूत्रानुसारी च वर्तते तदेव अभिमतमपि भवति। अनेन भाष्यग्रन्थेन इत्थं प्रतिपादितवान् भाष्यकारः। अग्रे सूत्रं वर्तते यस्य सूत्रस्य स्मरणमपि एतस्मिन् सूत्रव्याख्याने भाष्यकारेण काशिकाकारेण च विहितमस्ति। तस्यैव सूत्रस्य अत्र व्याख्यानं भवति कालविभागे चानहोरात्राणाम्। एतस्मिन् सूत्रे भविष्यति मर्यादावचने इति सूत्रात् भविष्यति इति अंशस्य मर्यादा वचने वरस्मिन् इति अंशस्य च अर्थात् संपूर्णं सूत्रम् एतत् अत्र अनुवर्तते। तेन काल मर्यादा विभागे सति अवरस्मिन् प्रविभागे भविष्यति काले अनद्यतनवत् प्रत्यय विधिर् न भवति। यथा अनद्यतने न भवति तथा अत्रापि न भवति। न चेत् अहोरात्र संबंधी विभागः तत्र सः विभागः अहोरात्र संबंधी न भवेत् तैस्तेषां च विभागे प्रतिषेधः तेषां विभागे अत्र प्रतिषेधः भवति। एवं पूर्वेणैव सिद्धे पूर्वेणैव भविष्यति मर्यादा वचने वस्मिन् इत्येव सूत्रेण सिद्धे इदं वचनं किमर्थं तो इदं वचनम् अहोरात्र निषेधार्थम् अर्थात् अहोरात्र विषये एतत्सूत्रस्य प्रवृत्तिर्भवेत् तदर्थम् एतत्सूत्रं वर्तते। पूर्वसूत्रः सर्वत्र प्रवृत्तिः भवति। तत्र प्रश्नः भवति एकमेव सूत्रं स्यात् भविष्यति मर्यादा वचने इत्यपि सूत्रं स्यात् एवं तदेवमपि सूत्रं स्यात् यः पूर्वम् आसीत्। तो एवं रीत्या अत्र विचारः भवति यत् कालमर्यादा विभागे सति अवरस्मिन् प्रविभागे भविष्यति काले अनद्यतनो प्रत्यय विधिर्न भवति न चेत् अहोरात्र संबंधी विभागः तैषां विभागे प्रतिषेधः पूर्वेणैव सिद्धे इदं यद् वचनं कृतं तत् अहोरात्रस्य निषेधार्थं वर्तते। अत्र योग विभागः तर्हि किमर्थः कृतः एकः एव योगः स्यात् इत्यपि कश्चन प्रश्नः उदेति। तस्य विषये अत्र काशिकाकारः प्रतिपादयति योग विभागः उत्तरसूत्रेषु अनुवृत्त्यर्थं सः योगः कृतः वर्तते इति तस्य तात्पर्यम्। योऽयं संवत्सरः आगामि तत्र यदवरम् आग्रहण्याः तत्र युक्ता अध्येष्यामहे तत्रौदनं भोक्ष्यामहे। अत्र काल विभागः वर्तते अहोरात्र विभागः नास्ति अत्र केवलं काल विभागः वर्तते। अतएव अत्र एतत् उदाहरणं भवितुम् अर्हति। भविष्यति इत्येव तस्य प्रवृत्तिः। तो योऽयं वत्सरः अतीतः तस्य यद् अवरम् आग्रहण्याः तत्र युक्ता अध्येष्यामहि तत्रौदनं भुञ्ज्महि इति प्रयोगः भवति। तो भविष्यति इति कथनान एवं भवति। अत्र किमस्ति तस्मिन् प्रयोगे भूतकालः गम्यमानः वर्तते इति कृत्वा अत्र न भवति। मर्यादा वचने इत्येव सूत्रस्य प्रवृत्तिः। तो योऽयं निरवधिकः कालः आगामि तस्य यदवरम् आग्रहणात् तत्र युक्ता अध्येतास्महे तत्रौदनं भोक्तास्महे। अत्र विशेष तत्र भविष्यति एवं तत्र अत्र विशेष रूपेण अत्र किं भवति मर्यादावचन यो निरवधिकः कालः अत्र तु जातम् अवरस्मिन् इति विषये तत्र उक्तमासीत् कालः आगामि यद् अवरम् आग्रहण्याः तत्र युक्ता अध्येतास्महे तत्र भोक्तास्महे। अत्र लृट् लकारस्य प्रयोगः न भवति अपितु अनद्यतनं मत्वा
अत्र लुटलकारस्य प्रयोगः कृतः वर्तते। अवरस्मिन् इत्येव अरस्मिन् विषये भवति, परस्मिन् विभाषां वक्ष्यति। परस्मिन् इत्येतत् विभाषा विकल्प विषये तत्र विधानं वर्तते। यथा अत्र अग्रे तत्र अनहोरात्राणिमिति किम्, एतस्य सूत्रे अनहोरात्राणामिति कथं दत्तं वर्तते, तस्य किं तात्पर्यम् उच्यते। त्रिविधम् उदाहरणम्, उदाहरणमत्र त्रिविधं भवति। किं किं वर्तते, योऽयं मासः आगामि तस्य यः अवरः 15 रात्रः, योऽयं 30 रात्र आगामि तस्य यः अवरः अर्धमासः, योऽयं 30 अहोरात्रः तस्य यः अवरः 15 रात्रः, तत्र युक्ता अध्येता स्महे तत्र सक्तून् पाता स्मः। अर्थात् अत्र अनहोरात्राणि विषये त्रिविधं तत्र अनहोरात्राणि विषये उदाहरणत्रयं भवति। प्रथमम् उदाहरणं वर्तते योऽयं मासः आगामि तस्य यः अवरः 15 रात्रः। इसमें कोई एतस्मिन् विषये किमपि तत्र अपरं तत्र नास्ति किमपि। तो अत्र योऽयं मासः आगामि तस्य अवरः 15 योऽयं 30 रात्रः आगामि तस्य यो अवरः अर्धमासः, योऽयं 30 अहोरात्रः आगामि तस्य यः अवरः 15 तत्र युक्ता अध्येता स्महे तत्र सक्तोपासना। पश्यन्तु तावत् अत्र कीदृशः प्रयोगः वर्तते। योऽयं मासः आगामि तस्य यः अवरः 15 रात्रः, एकः प्रयोगः। योऽयं 30 रात्रः आगामि तस्य अवरः अर्धमासः, योऽयं 30 अहोरात्रः आगामि तस्य अत्र यः अत्र तस्य यः अवरः 15 रात्रः तत्र युक्ता तत्र युक्ता अध्येता स्महे इत्येव प्रयोगः स्यात्। तत्र सक्तोपासना सर्वथा अहोरात्र स्पर्शे एव प्रतिषेधः, अतएव अत्र प्रतिषेधः लुट्लकारस्य न भवति। किं तात्पर्यम् आगतम् अत्र, यत् सर्वथा तत्र अहोरात्र प्रतिषेधः वर्तते तदेव भवति। एवं रूपेण अत्र विचारः एतस्मिन् सूत्रे काशिकाग्रन्थे वर्तते। अधुना भाष्यग्रन्थं पश्यामः। भाष्ये कीदृशः विचारः अत्र आगतः। अनहोरात्राणामि तद्विभागे प्रतिषेधः। अत्र भाष्यकारः कथयति, वार्तिकं तत्र एवं व्याचक्षाणः। अनहोरात्राणमिति चेत् तद्विभागे प्रतिषेधः वक्तव्यः। अनहोरात्राणमिति भवेत् चेत् तर्हि तस्य रात्राणां यः विभागः तस्मिन् विभागे प्रतिषेधः वक्तव्यः। योऽयं 30 रात्रः आगामि तस्य यो अवरः अर्धमासः। 30 रात्रः इत्युक्ते मासपरिणामकः भागः कालस्य, मासपरिमाणकः भागः कालस्य 30 रात्रः भवति। तस्य यः तस्य अवरः यः अर्धमासः तत्र किं भवति, अर्धमासः, अर्धमासानां तत्र एवं अनहोरात्राणि इत्युक्ते अत्र अहोरात्र प्रतिषेधार्थम् एतत् भवति। किन्तु एतत् न कथनीयं। किं कारणम्, अनिष्टत्वात्। अनिष्टत्वात् अत्रापि नाद्यतनवर इत्येव इष्यते, अर्थात् अद्यतन विषये वृत्तयो अतः अहोरात्राणां कथम् उचितं नास्ति इत्यर्थः। अहोरात्र प्रतिषेधार्थं चेत् तन्न किं कारणम्, अनिष्टत्वात् अत्रापि नाद्यतनवर इत्यस्य स्थितिर्भवेत्। तर्हि किं प्रयोजनं भवितुमर्हति सूत्रस्य इति प्रश्नः जागर्ति। तस्य उत्तरं वदति भाष्यकारः, इदं तर्हि प्रयोजनं भविष्यति इति वक्ष्यामि। इह मा भूत् यो मध्वागतः आपणिपुत्रा तस्य यदवरं साकेतम् इति तत्र विचारः न भवति, यत्र न भवेत्। किमर्थम्, तत्र नानिष्टत्वात्
अत्रापि न देतव इत्येव, अर्थात अत्र तत् अनिष्टं न भवति यत् अनिष्ट विषय भवान् चिन्तयति। कथम्? अत्रापि नाद्यतनवत् इत्येव इष्यते, अर्थात अनाद्यतनवत् विषये एव, अनद्यतनवत् विषये एव अत्र भविष्यति मर्यादा वचने वरस्मिन् इति सूत्रस्य प्रवृत्तिः जायते। एवं अत्र विषये यच्चिन्तनं वर्तते यत् अनहोरात्राणि इति चेत् विभागे प्रतिषेधः वक्तव्यः त्रिंशयोः त्रिंशतरात्रः आगामि तस्य यः अवरः अर्धमासः इति यः एतस्मिन् विषयः कथितः वर्तते तद्विषये वार्तिककारः कथते तैश्च विभागे प्रतिषेधः वक्तव्यः। तो तैश्च विभागे प्रतिषेधः वक्तव्यः। तो एवं रीत्या अत्र तत्र विभागाः अनेके वर्तन्ते। प्रथमः विभागः यः अस्ति तस्य उदाहरणं वर्तते योऽयं मासः आगामि तस्य यः अवरः 15 रात्रः इति उदाहरणं वर्तते। तत्र तद्वेश्यं विजानीयात्, तद्वेश्यम् अत्र ज्ञातव्यं वर्तते। अहोरात्राणाम् एव अहोरात्रैः विभागः प्रतिषेधः भवति। अहोरात्राणामेव अहोरात्रैः विभागे प्रतिषेधः भवति। तत् आचार्यः सुहृद्भूत्वा अन्वाचष्टे अनहोरात्राणां तेषां विभागे तैश्च विभागः एव रूपेण अत्र व्याख्यानं जातम्। तात्पर्यं किमायाति यत् काल विभागे च अनहोरात्राणि इति सूत्रं तत् अनहोरात्राणां विषये काल विभागे अनहोरात्राणां काल विभागे एव अनेन सूत्रेण लकारस्य स्थितिः भवति। अतएव तैश्च विभागे प्रतिषेधः वक्तः योऽयम् आगामि तस्य यः अवरः 15 रात्रः एवं रूपेण अत्र प्रयोगस्य स्थितिर्भवति। तद्वेश्यं विजानीयात्, अर्थात तन्मुख्यं न भवति, तद्वेश्यं विजानीयात्। अहोरात्राणाम् एव अहोरात्रैः विभागे प्रतिषेधः भवति। अहोरात्राणामेव अहोरात्रैः विभागे प्रतिषेधः भवति। तत्र किं वर्तते? तेषां विभागे तैश्च विभागः, अनहोरात्राणाम् इत्येषां विभागे तैश्च विभागः इति कल्पनीयम्। येन अस्य उदाहरणम् अत्र दत्तं वर्तते कैयट ग्रन्थे। अनहोरात्राणि इति सम्बन्ध सामान्य षष्ठी न कर्मणि षष्ठी नापि कर्तरि षष्ठी तेन यत् अहोरात्राणाम् अन्येन कालेन विभागः अन्यस्य वा अहोरात्रैः अहोरात्राणां वा अहोरात्रः यथा सर्वतः निषेधः इत्यर्थः तस्मिन् विषये एतस्य सूत्रस्य प्रवृत्तिर्भवति। एवं रीत्या एतद्विषये व्याख्यानं जातम्। अग्रे तत्र सूत्रं वर्तते परस्मिन् विभाषा। परस्मिन् विभाषा इति सूत्रस्य तात्पर्यं वदति कौशिकाकारः भविष्यति मर्यादा वचने इति अत्र अनुवर्तते। तेन काल विभागे च अनहोरात्राणाम् इति सर्वं सूत्रम् अनुवर्तते। फलतः एतस्य सूत्रस्य अर्थः भवति काल मर्यादा विभागे सति भविष्यति काले परस्मिन् प्रविभागे विभाषा अनद्यतनवत् प्रत्यय विधि न भवति न चेद अहोरात्र संबंधी प्रभागः। चेत अहोरात्र संबंधी प्रभागः नास्ति तर्हि मर्यादा विभागे सति भविष्यति काले परस्मिन् प्रविभागे विभाषा नद्यतनवत् प्रत्यय विधि न भवति न चेत अहोरात्र संबंधी प्रविभागः वर्तते। अत्र कार्यं किमस्ति? अवरस्मिन् वर्जं पूर्वम् अनुवर्तते। अवरस्मिन् वर्जं पूर्वम् अनुवर्तते इत्यस्य किं तात्पर्यं भवति? अर्थात् एतस्मिन् सूत्रे भविष्यति मर्यादा वचने वरस्मिन् इति सूत्रात् भविष्यति इति मर्यादा वचने इति च इति पदद्वयम् अनुवर्तते इति तात्पर्यं भवति। तेन किमायातम्? तो अत्र
अवरस्मिन् पूर्वेण प्रतिषेधः उक्तः सम्प्रति परस्मिन् प्राप्त एव विकल्पः उच्यते। पूर्वसूत्रेण अवरस्मिन् पूर्वेण प्रतिषेधः कथितः सम्प्रति परस्मिन् प्राप्तः इति वासः इत्युक्ते अत्र अवरस्मिन् पूर्वेण प्रतिषेधः उक्तः सम्प्रति परस्मिन् प्राप्त परस्मिन् अप्राप्त एव विकल्पः उच्यते इति अत्र प्रतिपादयन्ति। योऽयं संवत्सरः आगामी तस्य यत् परम आग्रहण्यः तस्य युक्ता अध्येष्यामहे अध्येतास्महे एवं रूपेण तत्र सूत्रे विकथितमस्ति। अग्रे एतस्मिन् विषये कीदृशः विचारः? अवरस्मिन् पूर्वेण प्रतिषेधः उक्तः तस्य यत् परम आग्रहण्यः तत्र युक्ता अध्येष्यामहे अध्येतास्महे तत्र सक्तुं पास्यामः तत्संग पातास्मः। अत्र कार्यद्वयं भवति, लकारो भवति लकारोऽपि भवति इत्यर्थः। एवम् अत्र चिन्तितवान् अत्रत्यः कश्चन प्राणिविशेषः। अग्रे तावद् विचारः वर्तते अनहोरात्राणाम् इत्येव एतत्सूत्रस्यापि प्रवृत्तिः भवति। योऽयं 30 रात्रः आगामी तस्य यः परः 15 रात्रः तत्र तु युक्ताध्येष्यामहे। अत्र योऽयं 30 रात्रः तस्य यः परः 15 तत्र युक्ताध्येतास्महे तत्सक्तुं पातास्मः अत्र न भवेत् लट् लकार एतदर्थम् अनहोरात्राणम् इत्युक्तं वर्तते। भविष्यति इत्येव अर्थात् भविष्यत्यर्थे भवति। तो एवं संवत्सरः अतीतः तस्य यत् परम आग्रहण्यः तत्र युक्ता अध्येमहि तत्तौदनम् अभुञ्जीमहि। अत्र किमस्ति? अत्र भविष्यति इत्यर्थः नास्ति, अतीत विषये वर्तते। अतएव अत्र लङ् लकारस्य स्थितिः भवति। मर्यादा वचने इत्येव एतत्सूत्रं वर्तते। योऽयं संवत्सरः निरवधिकः कालः आगामी तस्य यत् परम आग्रहण्यः तत्र युक्ता अध्येतास्महे तत्र सक्तुं पातास्मः। अर्थात् अत्र लट् लकारस्य प्रयोगः न भवति, तस्य निषेधः जायते। काल विभागे इत्येव एवम् अत्र अस्ति। अग्रे तावत् एतस्मिन्नेव काल विभागे इत्येव यो अध्वा गन्तव्यः आपाटलिपुत्रात् तस्य यत् परम कौशम्यः तत्र युक्ता अध्येतास्महे ओदनम् उक्तास्ति। एवं रीत्या एतस्य विचारः आयाति एतस्मिन्। अत्र उच्यते कालविभागे इत्येव योऽयम् अध्वा गन्तव्यः आपाटलिपुत्रात् तस्य यत् परम कौशम्यः तत्र युक्ता अध्येतास्महे। युक्ता अर्थात उचितं वर्तते, अध्येतास्महे इति लुट् लकारस्य प्रयोगः। ओदनं भोक्तास्महे इति सर्वत्र अनद्यतनवत् प्रत्ययाः अत्र उदाहार्याः भवन्ति। अद्यतनवत् कार्यं तत्र न प्रवर्तते। एवं नाद्यतनम् इत्युक्ते तत्र अनद्यतने कार्यं भवति। अनद्यतने अद्यतने न भवति, अनद्यतने एव भवति। न एवं क्षम्यताम्। अत्र सर्वत्र अनद्यतनवत् प्रत्यय उदाहरणम्। अद्यतनम् इत्युक्ते अद्यतन तुल्यम् अनद्यतनं तत्र अनद्यतनवत् प्रत्यय सर्वत्र अनद्यतनवत् प्रत्यय उदाहरणम्। अनद्यतन विषये एव ते प्रत्ययाः भवन्ति यत्र कालविभागस्य तादृशं स्वरूपं नास्ति इत्यर्थः। एवं एतत् सूत्रस्य व्याख्यानं सम्पन्नम्। अग्रे सूत्रं वर्तते, क्षम्यताम्, एतस्य सूत्रस्य विषये अत्र भाष्यकारः यद्यपि किमपि अधिकं नोक्तवान्, सामान्येनैव कथयति परस्मिन् विभाषा कस्मिन् परस्मिन् काल विभागे कुत एतत् योग विभागकरण सामर्थ्यात् अत्र वर्तते। एवं रूपेण अस्य विचारः अत्र दत्तः वर्तते। एतस्य कैयट ग्रन्थः एतस्य सूत्रस्य भवति यत् इह भविष्यति मर्यादा वचने वरस्मिन्
अनहोरात्राणाम एतेषाम इत्येक योगे कर्तव्य, यथा एक योगे कर्तव्य पृथक योग करणम एवं एतस्य विषये चिन्तनं वर्तते। तेन अत्र अयं योगः यः पृथक् कृतः वर्तते तत्र काल विभाग ग्रहण संबंधार्थमेव तद्वर्तते इति अत्र कैयटः चिन्तितवान्। नागेशः एतस्मिन् विषये किमपि अधिकं न लिखति, केवलं कैयटग्रन्थमेव व्याख्याति। लिंग निमित्ते लृङ् क्रियातिपत्तो इति सूत्रं प्रसिद्धं सूत्रं वर्तते। लृङ् लकारस्य विधायकम् एतत् सूत्रम्। एतस्य सूत्रस्य व्याख्यानं तावत् काशिका ग्रन्थे वर्तते। भविष्यति इत्यस्य अनुवर्तनम् अत्रापि भवति। हेतुमतो लिङ् इत्ययमादिकं लिङ्गः निमित्तं भवति। तत्र लिङ् निमित्ते भविष्यति काले लृङ् प्रत्ययः भवति। क्रियातिपत्तौ सत्यम्। अधिपत्यर्नाम तत्र सिद्धिः। क्रियातिपत्तिः क्रियायाः आपत्तिः इति क्रियायाः अति आपत्तिः इति क्रियातिपत्तिः अत्र भवति। तो एवं अत्र विचारः कश्चन कृतः आसीत्। अग्रे किमस्ति अत्र? तत्र लिङ् निमित्ते भविष्यति काले लृङ् प्रत्ययः भवति क्रियातिपत्तौ सत्याम् इति सूत्रार्थः निष्पद्यते। पुनः शृण्वन्तु। लिङ् निमित्ते भविष्यति काले लृङ् प्रत्ययः भवति क्रियातिपत्तौ सत्याम्। कुतश्चित् वैगुण्यात् अनभिनिवृत्तिर्क्रियायाः क्रियातिपत्तिः। क्रियातिपत्ति शब्दस्य कुतश्चित् वैगुण्यात् अनभिनिवृत्तिः क्रियायाः, क्रिया अनिवृत्तिर्न भवति कस्यचित् गुणिभागेन। तो एवं अग्रे एतस्मिन् विषये अत्र काशिकाकारः कथयति। दक्षिणेन चेत् आयास्यन् न शक्तं पर्याभविष्यत्। अत्र तथैव वर्तते। अत्र हेतुभावः अत्र विचारितः वर्तते। यदि कमलकमाह्वास्यत् दक्षिणेन मार्गेण न शक्तं पर्याभविष्यत्। अत्रापि तथैव हेतुमद्भावः कम्यमानः वर्तते। अभोक्षत् भवान् घृतेन यदि मत्समीपम् आगमिष्यत्। अत्र भूतकालः वर्तते। अत्र भूतकालः विवक्षितः भवति। अभोक्षत् भवान् घृतेन यदि मत्समीपम् आगमिष्यत्। अत्र भूतकालः, अतएव भूतेपि भवति भविष्यते अपि भवति। अतएव अत्र लिखितं वर्तते यत् लिङ् निमित्ते भविष्यति काले लिङ् भविष्यति लिङ् प्रत्ययो क्रियातिपत्तौ सत्याम्। कुतश्चित् वैगुण्यात् अभिनिवृत्ति क्रियातिपत्तिः दक्षिणेन चेत् स्यात् चेत् आयस्यन् न शक्तं पर्यभविष्यत्। अत्र भविष्यत्कालः। यदि कमलकम् आह्वस्यत् दक्षिणेन मार्गेण न शक्तं पर्याभविष्यत्। अत्रापि तथैव भूतकालः एव विवक्षितः वर्तते। अभोक्षत् भवान् घृतेन यदि मत्समीपम् इत्यादि भूतकालः। तो भविष्यत्कालोऽपि भूतकालोऽपि उभयकालद्वयम् अत्र विवक्षितं वर्तते। यद्यपि अत्र भविष्यति इत्यस्य अनुवृत्तेः सत्त्वात् अत्र भविष्यति कालिकम् एव एतत् स्वरूपं वर्तते। भूतविषये तत्र अग्रे तत्र सूत्रं भवति भूते च। अतः तत्र भूतकाले विषये तेन सूत्रेण कार्यं भवति। अनेन सूत्रेण केवलं भवति। अत्रापि हेतुमद्भावः संभावना अत्र भवति। हेतुमद्भावरूपः अत्र लिङ्गर्थः अत्र विवक्षितः भवति। भविष्यत् काल विषयम् एतत् वचनम्। भविष्यत् अपर्याय भवनं च हेतुमत्। भविष्यत् अपर्याय भवनं च हेतुमत्। तत्र हेतु भूतं च कमलकाह्वानम् इति कथितं वर्तते। लिङ्गे लिङ्गे बुद्ध्वा
तदतिपत्तिं च प्रमाणांतरात् अवगम्य वक्ता वाक्यं प्रयुक्ते। अर्थात क्रियातिपत्ते प्रयोग कथं भवति तो लिंगी लिंगी लिंगे बुद्ध्वा, लिंगी नाम हेतुमान, लिंगम नाम हेतु, तो हेतु मद भावे भावं बुद्धौ कृत्वा तदतिपत्तिं च प्रमाणांतरात्, तदुत्पत्ति प्रमाणांतरात् अन्यस्मात् प्रमाणात् ज्ञात्वा वक्ता वाक्यस्य प्रयोगं विदधाति। वक्ता वाक्यं प्रयुक्ते। यदि कमलकम् आह्वास्यन् न शक्तं पर्या भविष्यत्, एतस्मिन् विषये हेतुमतो आह्वाना पर्याय हेतुमतो आह्वान भवनयोः भविष्यत् काल विषयोः अतिपत्तिः इतः वाक्यात् अवगम्यते। एवं क्रियातिपत्तिः कथम् आगच्छति तस्मिन् विषये अत्र दर्शितवान् प्रयोगम्। अत्र एतस्मिन् विषये तत्र भाष्यकारः कथं व्याख्याति तावत् विचारयामः। साधनातिपत्तावपि, साधनस्य अतिपत्तौ अपि एतद् वक्तव्यं भवति। येन इहापि यथा स्यात् अभोक्षत भवान् मांसेन यदि मत् समीपम् आशिष्येत। अत्र किमस्ति, साधनातिपत्ति विषये वर्तते। अत्र साधनं मांसेन इति साधनं भवति, मांसः तु साधनत्वेन प्रयुक्तः, अतः अत्र हेतौ तृतीय अत्र वर्तते। न वक्तव्यम्, अर्थात एतस्य कथनस्य आवश्यकता नास्ति। नान्तरेण साधनं क्रियायाः प्रवृत्तिः अस्ति, अर्थात साधनं विना तत्र क्रियायाः तिष्ठति भवत्येव नहि। अतः अत्र एतत् न चिन्तनीयं, तत्स्वतः एव ज्ञायते। साधनातिपत्तिश्चेत् क्रियातिपत्तिरपि भवति। साधनातिपत्ति यदा भवति तदैव क्रियातिपत्तिः अपि भवति। तत् क्रियातिपत्तौ इत्येव सिद्धम्, अर्थात क्रियातिपत्तौ इति रीत्या एव साधनस्य अपि आपत्तिः सिद्धेत्। तदर्थम् अत्र एवं रूपेण तत्र एतस्य कथनस्य आशयः निष्पद्यते। यत् साधनातिपत्तिः यत्र भवति तत्रैव क्रियातिपत्तिरपि आयाति। इत्थमत्र विचारः सञ्जातः। अग्रे भूते च इति सूत्रं यथा पूर्वम् आसीत्, अत्र भूते इति सूत्रेऽपि लिङ् निमित्तौ लिङ् क्रियातिपत्तौ इति सम्पूर्णं सूत्रम् अनुवर्तते। भविष्यति इत्यस्य च अनुवृत्तिरत्र न भवति। तो लिङ् निमित्ते लृङ् क्रियातिपत्तौ इति सर्वम् अनुवर्तते। पूर्वेण भविष्यति विहितः, सम्प्रति भूते विधीयते। भूते च काले लिङ् निमित्ते क्रियातिपत्तौ सत्यां लृङ् लकारस्य विधानं भवति। उताप्यो इत्यारभ्य लिङ् निमित्तेषु विधानमेतत् प्राक् ततो विकल्पं वक्ष्यति। तो दृष्टः मया भवत्पुत्रः अन्नार्थी चङ्क्रम्यमाणः इति अत्र प्रयोगो भवति। अपरश्च द्विजः ब्राह्मणार्थी यदि स तेन दृष्टः अभविष्यत् तदा अभोक्षत् न तु भुक्तवान् अन्येन पन्था स गतः। अत्र भूतकालः विवक्षितः वर्तते। अत्रापि क्रियातिपत्तौ सत्यां लृङ्गकारस्य प्रयोगः भवति। एवं अत्र चिन्तितं। काशिका ग्रन्थे भाष्यकारः केवलम् एकम् एव वार्तिक ग्रन्थं प्रस्तूय तस्य व्याख्यानं करोति। भूते लृङ्गुताप्यादिषु, भूते लृङ् उताप्यादिषु द्रष्टव्यः। उताध्यैष्यत् अप्यध्यैषत्। अत्र उताध्यैषत्, अत्र उत शब्दस्य प्रयोगः, अत्र उ शब्दस्य प्रयोगः। अतः उभयत्र दोनों तत्र उभयोः तत्र उत अपि इत्यनयोः अत्र प्रयोगः कृतः वर्तते। अत्र गोताप्योः इति सूत्रस्य विषये अत्र चिन्तयति काशिकाकारः। भूते लिङ् निमित्ते लृङ्
क्रियातिपत्तौ इति सर्वम अनुवर्तते, अर्थात भूते इत्यपि अनुवर्तते, लिंग निमित्ते लिंग क्रियातिपत्तौ इति संपूर्ण सूत्र अनुवर्तते। भूताप्यो अत्र छेदः कः, वा उत आप्योः इति वर्तते वा अथवा किंचित् अन्यत्। काशिकाकारः कथयति अत्र वा इति आ इति उताप्योः इति अत्र शब्दत्रयं पदत्रयं वर्तते। तो वा इति विकल्पबोधिकः, आ उत इति ओत् एवं रूपेण वर्तते। पुनः वा नहीं, तत्र वा आ उत आप्योः एवं रूपेण अस्ति। तो वा वाच आच एवं रूपेण वा आ इति वकारः तत्र आकारे वर्तते। एवं तत्र वा आ उताप्यो इत्यत्र पूर्वं वा आ इत्यत्र संधि अनन्तरं उताप्यो इत्यनेन संधि कृते प्रयोगः तथा भूताप्यो इति सिद्ध्यति। अत्र यः आङ् वर्तते सः मर्यादावाचकः वर्तते, अविधिवाचकः नास्ति। अतएव अत्र काशिकाकारः कहते मर्यादायाम् अयम् आङ् न अभिविधौ, उताप्योः समर्थयोः लिङ् इति वक्ष्यति। अत्र लिङ् अपि लकारः एतस्मिन् विषये भवति। प्राग् एतस्मात् सूत्रावधेर् यत् इतः ऊर्ध्वम् अनुक्रमिष्यामः तत्र भूते लिङ् निमित्ते क्रियात्पत्तो लृङ् वा विकल्पेन भवति इति अधिकृतम् अत्र ज्ञातव्यं वर्तते। वक्ष्यति अत्र विभाषा कथमि लिङ् च, विभाषा कथमि लिङ् च इति अग्रे प्रयोगः भवति। कथं नाम तत्र भवान् वृषलम् अयाजिष्यत् यथा प्राप्तं च याजयेत् एवं व्याख्यानम् अत्र काशिका ग्रन्थे विहितः वर्तते। अत्र भूताप्यो इत्यत्र अधिकं व्याख्यानं भाष्यकारस्य नास्ति, केवलम् एतदेव प्रतिपादितं यत् विभाषा गरः प्रवृत्तौ प्रागुतापिभ्याम्, विभाषा गरः प्रवृत्तौ प्राक् उत अपिभ्याम् इति वक्तव्यम्। तो गरः विभाषा विकल्पेन गरः प्रवृत्ति विषये अत्र विषय अत्र उच्यते विभाषायां गरः प्रवृत्तौ प्राग् उतापिताभ्याम्। एतस्मिन् विषये किं करणीयं वर्तते, अर्थात प्राग वो तापिभ्यां सह वा इति यदा उच्यते तदा कश्चन दोषो न भवति। तदा आचार्य सुहृद्भूत्वा अन्वाचष्टे विभाषा गरः प्रवृत्तौ प्राग उतापिभ्याम्, अर्थात वैकल्पेन गरः प्रवृत्तौ विषये तत्र उत आपि इति प्राक् एव तस्य विधानं भवति, इतः न भवति। अग्रे तत्र सूत्रं वर्तते गरहायां लडपि जात्वोः इति यथा पूर्वम् आसीत्। एतस्य सूत्रस्य तात्पर्यं काशिका ग्रन्थे वर्तते गरः अत्र कुत्सा इति अनर्थान्तरम् अत्र तत्र अनर्थान्तरम् अर्थात अनर्थस्य कुत्सा इति अनर्थान्तरम् तत् गरः इत्यस्य भिन्न अन्यः अर्थः भवति। गरहायां गम्यमाना अपि जातोः उपपदयोः धातोः तत्र लट् लकारस्य प्रयोगः भवति। वर्तमाने लट् उक्तः कालसामान्ये न प्राप्नोति इति विधीयते अनेन सूत्रेण। काल विशेष विहितांश्चापि प्रत्ययान् अयं परत्वात् अस्मिन् विषये बाधते। अपि तत्र भवान् वृषलं याजयति, जातु तत्र भवान् वृषलं याजयति। गरः इत्यर्थे अहो अन्यायमेतत् लिङ् निमित्ताभावादिः क्रियातिपत्तौ लृङ् न भवति। एवं रूपेण एतस्य सूत्रस्य तत्र अर्थः अत्र कृतः वर्तते।
काशिका ग्रंथे अग्रे तावत् भाष्य ग्रंथे तत्सूत्रस्य विषये कीदृशः विचारः तावत् पश्यामः। गर्हायां लट् विधानानर्थक्यं क्रिया समाप्तेर्विवक्षितत्वात्। गर्हायां तत्र लड् विधानम् अत्र सार्थकं नास्ति, अनर्थकं वर्तते। किं कारणम् अनर्थकं वर्तते? क्रियायाः असमाप्तिः विवक्षितत्वात्। क्रियायाः असमाप्तिः अत्र भवति, अतः अत्र लड् विधानम् अत्र अनर्थकं जायते। क्रियायाः अत्र असमाप्तिः निर्विवक्षिता। असमाप्तिः नाम तत्र असमाप्तिः अर्थात् तत्र समाप्तिर्न भवेत्, तत्र क्रिया जायमाना एव स्यात् इत्यर्थः। तो क्रियायाः अपरिसमाप्तिः विवक्षिता वर्तते, क्रियायाः अत्र असमाप्तिः विवक्षिता। एष एव च नाम न्यायः वर्तमानः कालः। न्यायः वर्तमान कालः का है? यत्र क्रिया आरब्धा किंतु परिसमाप्ता न जाता। तो एवं वास्तविकः न्यायः वर्तमान कालः सविवक्षः। तत्र क्रियायाः तत्र क्रिया अपरिसमाप्ता भवति। तत्र वर्तमाने लड् इत्येव सिद्धम्। अतः एतत् सूत्रस्य आवश्यकता नास्ति। ये चेदित्थम् उच्यते। यदि वर्तमाने इत्येव अत्र तत्र लड् भवति शतृशानज तर्हि प्राप्नुता। शतृशानज तस्यापि आवश्यकता स्यात्। तेषां प्रवृत्तिर्न भवेत्, केवलं लटः हि प्रवृत्तिर्भवेत्। एतदर्थम् अत्र एतत् कृतं वर्तते। अतएव अत्र लिखितम् अत्र यदि वर्तमान लट् इत्येव अत्र लट् भवति शतृशानो अपि तर्हि प्राप्नुतः इत्येते शतृशानचौ अपि मां याजयन्तं पश्य। शतृशानच इति विषये प्रयोगं तत्र प्रस्तौति। पूर्वं शतृप्रत्ययान्तस्य प्रयोगः। अपि मां याजयन्तं पश्य। एवं शानच प्रत्ययस्य अपि मां याजयमानं पश्य एवं रूपेण अत्र प्रयोगः कृतः वर्तते। भाष्ये विचारः आगतः ग्राह्यां लडपि जातवोः इत्यनयोः। अग्रे तावत् अनवक्लिप्त्यमर्षयोरकिंवृत्तेऽपि इति सूत्रं व्याख्यातं भवति। एतस्मिन् सूत्रे काशिका ग्रन्थे कीदृशः विचारः? अत्र काशिकाकारः कथयति गर्हायाम् इत्यस्य अनुवृत्ति अत्र न भवति। अनवक्लिप्तिः एतस्य तात्पर्यं भवति असंभावना। अवक्लिप्तिः संभावना, अनवक्लिप्तिः असंभावना। अमर्षा इत्यस्य अर्थः भवति अक्षमा। यत्र क्षमः कर्तुं न शक्यते तत्र अमर्षा भवति। किंवृत्ते अकिंवृत्ते च उपपदे अनवक्लिप्त अमर्षयोः अर्थयोः विद्यमानः यः धातुः तस्मात् धातोः लिङ्लकारस्य लुट् नारायण तत्र लट् लकारस्यापि स्थितिर्भवति। सर्वलकाराणाम् अयम् अपवादः वर्तते। बहुवचः पूर्वनिपातः लक्षण व्यभिचार चिह्नम्। बहुवचः पूर्वनिपातः। बहुवचः अत्र पूर्वमेव तत्र किं भवति? बहुवचः पूर्वनिपातः लक्षण व्यभिचार चिह्नम्। पूर्वनिपातः कथं भवति? लक्षण व्यभिचार चिह्नम्। बहुवचः पूर्वनिपातः लक्षण व्यभिचार चिह्नम् भवति। तेन यथासंख्यं न भवति। अनवक्लिप्तौ तावत् नावकल्पयामि न संभवयामि न श्रद्धते तत्र भवान् नाम वृषलं याजयेत् इति प्रयोगः वर्तते। अनवक्लिप्ति यथा पूर्वोक्तः अनवक्लिप्तिः असंभावना। नावकल्पयामि न संभावयामि न श्रद्धते तत्र भवान् नाम वृषलं याजयेत्। अत्र वृषलस्य याजनम् अत्र गर्हः भवति इति कृत्वा तथा न संभाव्यम् अर्थात् तथा संभावना अस्माभिः न क्रियते। तत्र भवान्
नाम वृषलम याजयिष्यति। को नाम वृषली यम तत्र भवान वृषलम याजयेत्। को नाम वृषलः यम भवान यम तत्र भवान वृषलम याजयेत्। को नाम तत्र भवान वृषलम याजयिष्यति। अमर्ष एते सर्वे प्रयोगाः तत्र अनवक्लृप्त विषयकत्वः सन्ति। अधुना अमर्ष विषये न मर्शयामि तत्र भवान् वृषलं याजयिष्यति। को नाम वृषलो यद् भवान् याजयेत् याजयिष्यति एवं प्रयोगः वर्तते। भूत वैक्षणता क्रियति पत्तौ वा लृङ् लकारः विकल्पेन लृङ् लकारः भवति भविष्यति। अत्र च किं भवति लृङ् लकारः लट् लकारो भवति लृङ् लकारो भवति एवं रूपेण एतस्य विषये विचारः आयाति। भूत विवक्षायां तु क्रियात्वत्तौ विकल्पेन लृङ् लकारः भवति भविष्यति नित्यम्। नावकल्पयामि तत्र भवान् वृषलम् अयाजयिष्यत् एवं रूपेण एतस्य विषये विचारः सञ्जातः। अग्रे तत्र भाष्यकारः एतस्मिन् विषये किं वक्ति किं वृत्तस्य अनधिकारात् उत्तरत् किं वृत्त ग्रहणम् अनर्थक्यम्। किं वृत्तस्य तत्र अधिकारः नास्ति अन्यत्र एतस्मिन् सूत्रे विहितं वर्तते। तो उत्तरत्र अकिंवृत्त ग्रहणानर्थक्यम्। उत्तरत्र अकिंवृत्त इत्यस्य आवश्यकता नास्ति यतोहि तस्य कश्चन प्रयोगः एव न वर्तते। किंवृत्तस्य अनधिकारात् उत्तरत्र अकिंवृत्त ग्रहणस्य आवश्यकता नास्ति अनर्थकं भवति कुत्रचित् ग्रहणं वर्तते इति चेत् निवृत्तं किंवृत्ते इति किंवृत्ते अन्यत्र निवृत्तं वर्तते अर्थात अत्र अकिंवृत्ते कार्यं भवति। तो किंवृत्ते तो किम अत्र निवृत्तं किंवृत्ते इति चेत् तस्मिन् निवृत्ते अविशेषेण किंवृत्ते किंवृत्ते च भविष्यति। अर्थात अनवक्लृप्तमर्षयोर अकृंवृत्तेऽपि अत्र किंवृत्ते इति पदं न दीयते चेत् तर्हि तस्मिन् निवृत्ते अविशेषेण किंवृत्ते च निवृत्ते अनिवृत्ते तत्र तस्मिन् निवृत्ते अविशेषेण सामान्येन किंवृत्ते च अकिंवृत्ते च भविष्यति। अतः अत्र किंवृत्तस्य अनधिकारात् उत्तरत्र अकिंवृत्त ग्रहणम् अत्र उचितं न वर्तते। प्रयोजन विषय चिंतन भवति। इदं तर्हि प्रयोजनम् उपपद संज्ञां वक्ष्यामि। उपपद संज्ञा विषये तस्य आवश्यकता स्यात्। उच्यते उपपद संज्ञा वचने किं प्रयोजनम्। उपपद संज्ञा विषये प्रयोजनं तत्र प्रस्तौति उपपदवति इति समासः यथा स्यात्। अतिङिति प्रतिषेधः प्राप्नोति तर्हि किं भविष्यति। भविष्यदधिकार विहितस्य लृटः सत्संज्ञौ उच्यते। भविष्यदधिकार विहितस्य लृटः सत्संज्ञौ उच्यते। सत्संज्ञौ नाम शत्रुशानच इति प्रत्ययो कथ्यते। अविशेष विहितश्च अर्थात विशेष विधानं तस्य नास्ति। तो एवं काशिका ग्रंथ दृष्ट्या अथ च भाष्यकार दृष्ट्या अत्र भविष्यति मर्यादा वचने वरेस्मिन् काल विभागे च अहोरात्राणां परस्मिन् विभाषा लिंग निमित्ते लृङ् क्रियाधिपत्तौ भूते च वोताप्योः गरहयां लडपि जातवोः एतानि सूत्राणि अथ च अनकृत्यामर्षयोरकिंवृत्तेऽपि च इत्यपि सूत्रम् एतानि सर्वाणि सूत्राणि अत्र व्याख्यातानि। अद्य सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।